Om and welcome to all the Divine Atma Jyotis to today's Gita Yoga. ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय ॐ गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः ॐ श्रीं ह्रीं सरस्वत्यै नमः ॐ श्रीं ह्रीं सरस्वत्यै नमः Om Shri Om. Reem Namaha Hari Tat Tatsat Shri Guru bhyo Namaha Hari Om, everyone, and welcome to today's session of Gita Yoga. Today, let us learn 2.7, 2.8, and 2.9. As usual, you will hear Padmaji's voice, following followed by that, my voice. मै वॉय आलो प्लीज रिपीट प्लीज बी एन यू टैंड रिपीट्य द

निश्चितम् निश्चितम् ब्रूहि ब्रूहि तत् तत् मे मे शिष्यः शिष्यः ते ते आहम् आहम् शाधि शाधि माम माम त्वाम

धर्मसम्मूढचेताः यच्छ्रेयस्याश्चितम्मेयः स्यान्निश्चितम् ब्रूहितन्मे शिष्यस्तेऽहम् शाद्धि माम् त्वाम् प्रपन्नम् शिष्यस्तेऽहम् धि मां त्वां प्रपन्नम् कार्पण्यदोषोपहतस्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः कार्पण्यदोषोपहतस्वभावः पृच्छामि त्वाम् धर्म समूढचेता हा यच्छ्रे यस्यान निश्चितम् ब्रूहितनम् शिश्यस्ते हम शाधि मांतुआ प्रपन्नम् यच्छ्रे यस्यान निश्चितम् ब्रूहितनम् हम शाधि मां त्वाम् प्रपन्नम् कार्पण्यदोषोपहतस्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः यच्छ्रेयस्यान्निश्चितम् ब्रूहितन्मे शिष्यस्तेऽहं शाधि मां त्वां प्रपन्नम् कार्पण्यदोषोपहतस्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः यच्छेयः स्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहम् इस्ट्रक्ट मी फ सर्टन वाट इज बेस्ट फॉर मी नव्यद बहुत ಗೊಂದಲಕ್ಕೊಳಗಾಗಿದ್ದೇನೆ ಹಾಗೂ ಆತಂಕ ಮತ್ತು ಹೃದಯ ದೌರ್ಬಲ್ಯದಿಂದ ಕುಂದಿದ್ದೇನೆ ನಾನು ನಿನ್ನ ಶಿಷ್ಯ ಮತ್ತು ನಿನಗೆ ಶರಣಾಗಿದ್ದೇನೆ ದಯವಿಟ್ಟು ನನಗೆ ಯಾವುದು ಉತ್ತಮ ಎಂದು ಖಚಿತವಾಗಿ ಸೂಚಿಸಿ

इन्द्रियाणाम इन्द्रियाणाम अवाप्य अवाप्य भूमाव भूमाव असपत्नं असपत्नं रिद्धं रिद्धं राज्यं राज्यं सुराणां सुराणां अपि अपि च च अधिपत्यम अधिपत्यम नहि प्रपश्यामि ममापनुद्याद नहि प्रपश्यामि ममापनुद्याद यच्छोकमुच्छोषणमिन्द्रियाणाम यच्चोकमुच्चोषणमिन्द्रिया अवाप्यूमा अवाप्य मृद्ध अवाप्य भूमा वसपत्नमृद्धम् राज्यं सुराणामपि चाधिपत्यम् राज्यं सुराणामपि चादीपत्यम् नहि प्रपश्यामि ममापनुद्याद् यच्छो कमुच्छो नहि प्रपश्यामि ममापनुद्याद् यच्छो कमुच्छो शनमिंद्रियानम् अवाप ्यूमा वसपत्न वृद्धम राज्यम सुराम चाधिपत्यम अप्य भूमत्न वृद्धम राज्यम सुराम चाधिपत्यं नपश्यामी मनुद्या

దట్ ఇస్ డ్రై మై సెన్సెస్ ఈవెన్ ఇఫ్ ఐ విన్ ప్రాస్పరస్ అండ్ అన్ కింగ్ ఆన్ దర్త్ ఆర్ గేన్ సోవరంటీ లైక్ ద సెలెస్టియల్ గోడ్స్ ಐ ವಿಲ್ ಬಿ ಅನೇಬಲ್ ಟು ಡಿಸ್ಪೆಲ್ ದಿಸ್ ನನ್ನ ಇಂದ್ರಿಯಗಳನ್ನು ಬಿಸಿಯಾಗಿಸುತ್ತಿರುವ ಈ ವೇದನೆಯನ್ನು ಓಡಿಸಲು ನನಗೆ ಯಾವುದೇ ಮಾರ್ಗವಿಲ್ಲ ನಾನು ಭೂಮಿಯ ಮೇಲೆ ಸಮೃದ್ಧ ಮತ್ತು ಅಪ್ರತಿಮ ರಾಜ್ಯವನ್ನು ಗೆದ್ದರೂ ಅಥವಾ ದೇವತೆಗಳಂತೆ ಸಾರ್ವಭೌಮತ್ವವನ್ನು ಗಳಿಸಿದರೂ ಈ ದುಃಖವನ್ನು ಹೋಗಲಾಡಿಸಲು ನನಗೆ संजय संजय उवाच एवं एवम् उक्त्वा उक्त्वा ऋषिकेशं कृषीकेशं गुडाकेशः गुडाकेशः परंतप परंतप न न योत्सय योत्सय इति इति गोविंदं गोविंदं उक्त्वा उक्त्वा तुष्نين तुष्نين बभूव बभूव ह ह सञ्जय उवाच सञ्जय उवाच एव मुक्त्वा ऋषिकेशम् एवमुक्त्वा हृषिकेशम् गुडाकेशः परन्तप गुडाकेशः

सञ्जय उवाच एवमुक्त्वा ऋषी केशम् गुडाकेशः परन्तप एवमुक्त्वा हृषी केशम् गुडाकेशः परन्तप न इति गोविन्दम् तूष्णीं बभूवः न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः सञ्जय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेशः परन्तप नयोत् इति गोविन्दम् उक्त्वा तूष्णीं बभुवः सञ्जय उवाच एवमुक्त्वा हृषिकेशं गुडाकेशः परन्तप न योत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः Sanjaya said, Having thus spoken, Parantapa, Gudakesha addressed Rishi Kesha, Govinda, I shall not fight, and became silent. Here, the meaning of Parantapa is punisher of enemies, while Guda Kesha means the one who has control over the sleep. And ಇಫ್ ವಿಶನ್ಸ್ಟರ್ ಸಂಜಯನು ಹೇಳಿದನು ಹೀಗೆ ಹೇಳಿದ ನಂತರ ಪರಂತಪ ಗುಡಾಕೇಶನು ಋಷಿಕೇಶನನ್ನು ಉದ್ದೇಶಿಸಿ ಹೇಳಿದನು ಗೋವಿಂದ ನಾನು ಯುದ್ಧ ಮಾಡುವುದಿಲ್ಲ ಮತ್ತು ಮೌನವಾದನು ಇಲ್ಲಿ ಅರ್ಜುನನ ಎರಡು ಹೆಸರುಗಳು ಇದೆ ಪರಂತಪ ಎಂದರೆ ಶತ್ರುಗಳನ್ನು ಶಿಕ್ಷಿಸುವವನು ಗುಡಾಕೇಶ ಎಂದರೆ ನಿದ್ರೆಯನ್ನು ಗೆದ್ದವನು ಎಂದು ಹಾಗೆಯೇ ಶ್ರೀಕೃಷ್ಣನ ಎರಡು ಹೆಸರುಗಳು ಹೃಷಿಕೇಶ ಎಂದರೆ ಇಂದ್ರಿಯ ಮತ್ತು ಮನಸ್ಸುಗಳ ಒಡೆಯ ಹಾಗೂ ಗೋವಿಂದ ಎಂದರೆ ಇಂದ್ರಿಯಗಳಿಗೆ ಆನಂದವನ್ನು ಕೊಡುವವನು ಎಂದು असोम सॉरी ओ सद्गमय तमसो तमसोम ज्योतिर्गमय मृत्योर्मा अमृत गमय शांति शांति करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम् <coughs> लोकाः समस्ताः सुखिनो भवन्तु लोकाः समस्ताः सुखिनो भवन्तु हरिः ओं तत् सत् सर्वं श्रीकृष्णार्पणमस्तु हरि ओम् अण्ड् थेङ्क्व्रिवन् फर् जनिङ्ग् टुडे